एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रस्तोत्री रत्नावली शर्मा। हुतात्म सप्ताहस्य अन्तिम दिवसे अद्य अमर हुतात्मनः प्रति आराश्रम श्रद्धाञ्जलि समर्प्यते। अस्मिन् अवसरे देशव्यापी रूपेण विभिन्नः कार्यक्रमाः आयोजिताः सन्ति। शुक्रराज गंगालाल धर्मभक्त दशरथ चन्द प्रभृतीनां हुतात्मनां विपुल योगदानेन आत्मबलिदानेन च चतुरधिक शतवर्षाणि यावत् शासनं विदधतः राणा सर्वकारस्य समाप्तिः सप्ताधिक 200तमे विक्रमवर्षे नेपाली प्रजातन्त्रस्य प्राप्तिश्च सम्भूते आस्ताम्। हुतात्म दिवसस्य उपलक्ष्ये राष्ट्रपति प्रभृतिभिः नेतृभिः शुभकामना सन्देशाः प्रदत्ता वर्तन्ते। सन्देशे राष्ट्रपति रामचन्द्र पौडेलः निगदति संविधानेन गणतन्त्रेण च परिलक्षितं मर्म आत्मसात् कृत्य सबल शान्तेः सुशासनस्य विकासस्य समृद्धेश्च आकांक्षायाः पूरणं प्रति अग्रसरेषु सत्सु एव हुतात्मनां सम्मानः भवितुम् अर्हति। सन्देशे राष्ट्रपतिः पौडेलः नेपालस्य नेपालिनां च स्वाधीनतायाः कृते त्यक्तप्राणानां जनानां आकांक्षां सफलयितुं सर्वैः स्वस्वपक्षतः दायित्ववाहितया उल्लेखनीया भूमिका निर्वोढव्येति बलं ददाति। सन्देशे उपराष्ट्रपति रामसहाय प्रसाद यादवः हुतात्मनां सम्मानाय त्यागस्य आहुतेश्च स्मरणं कृत्वा समाजे जागरणस्य सञ्चेतनायाश्च प्रसारणम् आवश्यकमस्ति। अमर हुतात्मभिः प्रदत्तस्य बलिदानस्य ऋणस्य प्रतिदानं कर्तुं न शक्यते इति उल्लिखन् उपराष्ट्रपतिः यादवः वीर हुतात्मनां स्वप्नम् आकांक्षाञ्च सफलयितुं सम्पूर्णैः राजनीतिक दलैः नागरिक समाजेन च दृढ संकल्पेन उच्च मनोबलेन पवित्रेण मनसा वचनेन कर्मणा च प्रवर्तनीयमित्यत्र बलं प्रादात्। हुतात्म दिवसस्य अवसरे पूर्व राष्ट्रपतिना विद्यादेवी भण्डारिणा नेपाली कांग्रेस दलस्य सभापतिना पूर्व प्रधानमन्त्रिणा च शेरबहादुर देउवाभिधेन च शुभकामना सन्देशौ प्रदत्तौ स्तः। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः निगदति 58,200तम विक्रमवर्षे विहितस्य नारायणहिटी प्रासाद हत्याकाण्डस्य अनुसन्धानं विधास्यते। बारा जनपदस्य सिमरा विमानस्थले ह्यः सञ्चारकर्मिभिश्च भाषमाणः प्रधानमन्त्री प्रचण्डः तात्कालिकस्य राज्ञः वीरेन्द्रस्य वंशस्य विनाशनत्वेन विहितस्य नारायणहिटी प्रासाद हत्याकाण्डस्य अनुसन्धानं विधास्यते इति असूचयत्। प्रधानमन्त्री प्रचण्डः संघीय लोकतान्त्रिक गणतन्त्रेण सर्वेभ्यो नागरिकेभ्यः स्वतन्त्रतायाः अधिकारः प्रदत्तोऽस्तीत्यतः अस्याः व्यवस्थायाः विरुद्धे संस्थिते षड्यन्त्रपूर्ण गतिविधिनाञ्च सौविध्यं कस्मै अपि नास्ति इति स्पष्टीकृतवान्। ह्य एव बारा जनपदस्य जितपुर सिमरो उपमहानगरपालिकायाः विशेषार्थिक क्षेत्रस्य अवलोकनस्य पश्चात् स्थानीय व्यवसायिभिः सह विहितायाम् अन्तर्क्रियायां प्रधानमन्त्री प्रचण्डः नैज क्षेत्राय विश्वासं दापयित्वा निवेशनस्य वातावरणं निर्मीयते इति प्रतिबद्धतां व्यक्तवान्। प्रधानमन्त्री प्रचण्डः रुग्णोद्योगान् सञ्चालयितुं विशेषार्थिक क्षेत्राय महत्वं प्रदाय नैज क्षेत्रस्य सर्वकारस्य च समन्वयेन उद्योगानां सञ्चालनाय बलं प्रादात्। पूर्वेद्यो एव कर्णाली स्वास्थ्य विज्ञान प्रतिष्ठानस्य नवमीं सभां सम्बोधयन् प्रधानमन्त्री प्रचण्डः नेपालः उच्चशिक्षायाः केन्द्रं विधातव्य इति प्रावोचत्। प्रधानमन्त्री प्रचण्डः उदैरयत् प्रतिष्ठानेन कर्णाली प्रदेशस्य सुदूरपश्चिम प्रदेशस्य च अति पश्चवर्तीनां क्षेत्राणां जनतासु प्रत्यक्षं सेवा प्रवाहेण सहैव दक्ष जनशक्तेः उत्पादनं च विधीयमानं वर्तते। तदवसरे प्रधानमन्त्री प्रचण्डः प्राकृतिक स्रोतसां सम्पदां च बहुआयामिकम् उपयोगं विधाय कर्णाली प्रदेशेन औषधानाम् उत्पादनाय विशेषः प्रयासः विधातव्यः इति परामृशत्। नैज क्षेत्रस्य दूरसञ्चार सेवा प्रदायकस्य एन्सेल संस्थानस्य अंशभागितायाः क्रय विक्रयणयोः सम्बन्धे अध्येतुं संघटितया अनुसन्धान समित्या ह्यः प्रधानमन्त्रिणः पुष्पकमल दाहाल प्रचण्डस्य समक्षं प्रतिवेदनं प्रस्तुतं वर्तते। ह्यः संचार सूचना प्रविधि मन्त्रिणः रेखा शर्मणः उपस्थितौ समितेः संयोजकः टङ्कमणि शर्मा दंगालः प्रधानमन्त्रिणः समक्षं प्रतिवेदनमेतत् प्रस्तुतवान्। सर्वकारेण गत मार्गशीर्ष मासस्य 21 दिवसे एन्सेल दूरसञ्चार संस्थानस्य अंशभागितायाः क्रय विक्रयणयोर्निर्णयस्य सम्बन्धे प्रचलित विधेः परिचालनायाः विषये राजस्वस्य नेपाले वैदेशिक निवेशनस्य सम्बन्धे प्रस्तावित प्रभावस्य च विषयौ च अध्येतुं पूर्व महालेखा परीक्षकस्य दंगालस्य संयोजकत्वे समितिरियं संघटिता आसीत्।
संचार र सूचना प्रविधि मन्त्री रेखा शर्मा निगदति सर्वकारीय संचार माध्यमै जनतां प्रति उत्तरदायी विभाव्यम् प्रतिनिधि सभायाः शिक्षा स्वास्थ्य सूचना प्रविधि समितेः ह्यस्तनोपवेशे मन्त्री शर्मा रेडियो नेपालम नेपाल टेलिभिजनम च एकीकृत्य अतिरिक्तम उत्तरदायी संचार माध्यमं विकसयितुं सार्वजनिक प्रसारण विधेयकं निर्मितमस्तीति समस्पष्टयत् मन्त्री शर्मा अभाषत सर्वकारेण प्रस्तुतं सार्वजनिक प्रसारण विधेयकं सम्बद्धै पक्षै संशोधनकर्तृभिः सांसदैः विज्ञैश्च सह गभीरेण विमृश्य निष्कर्षे प्रापयते राष्ट्रिय सभातः उत्पन्नं सार्वजनिक विधेयकमाधृत्य रघुजी पन्त गगन कुमार थापा योगेश भट्टराई ठाकुर गैरे महेश कुमार बर्तौला माधव सापकोटा प्रेम सुवाल ज्ञानु बस्नेत सुवेदी संजय कुमार गौतमश्च संशोधन प्रस्तावं पञ्जीकारितवन्तः सन्ति उपप्रधान रक्षा मन्त्री पूर्णबहादुर खड्का भाषते सर्वकार सञ्चालने राज्य सञ्चालने च संलग्नैः सर्वैः जनैः जनतां प्राथमिकतायां संस्थाप्य कार्यं विधातव्यम् खरिपाटीवर्तिनः नेपाली सैनिक प्रतिष्ठानस्य निरीक्षणस्य क्रमे उपप्रधानमन्त्री खड्का संविधानेन राज्यशक्तेः मूलं स्रोतः सार्वभौम सत्ता च नेपाली जनतायां निहिते स्त इत्यतः जनतां प्राथमिकतायां संस्थाप्य कार्यं करणीयम् इत्यत्र बलं प्रादात् संघीयतायाः मर्मणः अनुसारेण उद्योगानां पञ्जीकरणं निरसनम् अनुगमन प्रक्रियां च व्यवस्थापयितुं सांसदाः बलं ददति प्रतिनिधि सभायाः कृषि सहकारी प्राकृतिक स्रोतस् समितेः ह्यस्तनोपवेशे खाद्य स्वच्छता विधेयकस्य संशोधनकर्तारः सांसदाः साधारण जनानां सहजतायै उद्योगानां पञ्जीकरणम् अनुगमनं निरसन प्रणालीं च सबलीकर्तुं बलं प्रादुः सांसदाः संघस्य प्रदेशानां स्थानीय स्तराणां उपभोक्तॄणां सम्बद्ध पक्षाणां च सहभागितायाम् अनुगमनं प्रभावकारी विधातव्यम् इत्युक्तवन्तः उपवेशे उद्योग वाणिज्यापूर्ति मन्त्री रमेश रिजालः उद्योगानां प्रकृतेः व्ययस्य चाधारेण संघ प्रदेश स्थानीय स्तराणाम् उद्योगानां पञ्जीकरणस्य अनुगमनस्य च कार्यं विधीयमानमस्तीति अज्ञापयत् काष्ठमण्डप उपत्यका पराधानुसन्धान कार्यालयस्य समूहेन अजरबैजान देशं प्रेषयिष्यते इत्युक्त्वा 33 लक्षाणां रूप्यकाणां वञ्चकः वैदेशिक परामर्श प्रदायक संस्थायाः सञ्चालकः निगृह्य ह्य सार्वजनिकृतो वर्तते निगृहीतः बारा जनपदस्य कोलवी नगरपालिकायाः चतुर्थ वडा क्षेत्र निवासी 33 वर्षीयः रामशरण शिवाकोटी अस्तीति काष्ठमण्डप उपत्यका पराधानुसन्धान कार्यालयस्य प्रवक्ता प्रहरी उपरीक्षकः रविन्द्र रेग्मी अज्ञापयत् त्रिभुवन विश्वविद्यालयेन ह्यस्तनात् दिवसात् परीक्षा सम्बद्धायाः सेवायाः वैद्युत सञ्जालस्य माध्यमेन प्रदानं प्रारब्धं वर्तते अतः परं विद्यार्थिनः प्रमाणपत्राणां कृते गृहादेव आवेदनं प्रदातुं शक्नुवन्ति विश्वविद्यालयस्य कार्यवाहक उपकुलपतिः शिवलाल भूषालः वल्खुस्थितस्य परीक्षा नियन्त्रण कार्यालयात् सेवामिमां शुभारभत तदवसरे कार्यवाहकोपकुलपतिः भूषालः परीक्षया सम्बद्धानि सर्वाणि कार्याणि वैद्युत सञ्जाल माध्यमेन विधातुं विश्वविद्यालयस्य अभियानं सफलं भविष्यतीति विश्वासम् अभिवेनक दीर्घकालिक प्रयासस्य पश्चात् नेपालगञ्ज स्थानात् कैलाश मानसरोवर स्थानाय प्रत्यक्षम् उड्डयनं प्रारब्धं वर्तते श्रीवायु सेवायाः आरक्षण विमानस्य माध्यमेन सेवेयं प्रारब्धा वर्तते इति समाचारः।